मंगलं भगवान विष्णु मंगलं गरुड़ध्वजः मंगलं पुंडरीकाक्षः मंगलं पुरुषोत्तमः माधवो माधवो वाक्यं माधवो माधवो हरिः स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। मंगलं भगवान विष्णु मंगलं गरुड़ध्वजः मंगलं पुंडरीकाक्षः मंगलं पुरुषोत्तमः माधवो माधवो वाक्यं माधवो माधवो हरिः। स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। मंगलं गरुड़ध्वजः मंगलं पुंडरीकाक्षः मंगलं पुरुषोत्तमः माधवो माधवो वाक्यं माधवो माधवो हरिः। स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। मंगलं गरुड़ध्वजः मंगलं पुंडरीकाक्षः मंगलं पुरुषोत्तमः
माधवो माधवो वक्यं माधवो माधवो हरिः स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। माधवो माधवो वक्यं माधवो माधवो हरिः स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। ॐ मङ्गलं भगवान् विष्णो मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलं पुरुषोत्तमः माधवो माधवो वक्यं माधवो माधवो हरिः स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्। शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। ॐ मङ्गलं भगवान् विष्णो मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलं पुरुषोत्तमः माधवो माधवो वक्यं माधवो माधवो हरिः स्मरन्ति साधवः नित्यं सर्वकार्येषु माधवम्।
शुक्लं वरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये स्मृतेः सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्।